वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायण मूर्तिः। अद्य वैयाकरण सिद्धांत लघुमंजूषायां शब्दबोध सहकारी कारणेषु आसक्तिः इत्यंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति वाक्यार्थबोध सहकारी कारणानां परिचयः, द्वितीयः अंशः मन्दस्य आसक्तिरति शब्दबोधे कारणम् इति प्रतिपादनम्, तृतीयः अंशः दर्शनान्तरे आसक्ति स्वरूपं किम् इति निरूपणम्, चतुर्थः अंशः तात्पर्यज्ञानं शब्दबोध कारणम् इति प्रतिपादनम्, अंतिमः अंशः दर्शनान्तरे दर्शितं यत् तात्पर्यस्य स्वरूपं वर्तते तन्निरूपणम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः: शब्दबोधं प्रति आकांक्षायाः एवं योग्यतायाः यथा कारणत्वं तद्वत् आसक्तेरपि कारणत्वं इति नैयायिकानां मतम्। मन्दस्य अविलम्बेन शब्दबोधे आसक्तेः कारणत्वम्। अन्वयपदार्थानां तद्बोधक पदानाञ्च प्राथमिकोपस्थितिः आसक्तिः। अमन्दानां बोधे आसक्तेः कारणत्वं नास्ति। अनानुपूर्व्येनापि सन्निविष्टानां यथेष्टम् अभिसम्बन्धः भवति। पात्रमाहर आहरपात्रम् इति अव्यवधानेन अन्वयप्रतियोग्युपस्थितिः आसक्तिः इति मणिकारैरुक्तम्। तात्पर्यसन्देहे तन्निश्चायकाः संयोगो विप्रयोगश्च इत्यादि कारिकया निरूपिताः संयोग विप्रयोगादयः। दर्शनान्तरे तात्पर्यस्य लक्षणं किम् इति प्रतिपादनम्। पदार्थ संसर्गात्मक वाक्यार्थबोधं विना श्रोतुः प्रवृत्तिः न भवति अथवा निवृत्तिरपि नैव दृश्यते। वाक्यघटकेषु पदेषु ज्ञातेषु अर्थात् पदज्ञानेन पदार्थबोधः अपेक्षते। वृत्तिज्ञानसहकारेण पदार्थानाम् उपस्थितिः भवति। पदार्थोपस्थितौ सत्याम् आकांक्षा योग्यता आसक्तिः एवं तात्पर्यज्ञानम्। तद्वशात् पदार्थानां संसर्गरूपस्य वाक्यार्थस्य बोधः भवति। अयमेव शब्दबोधः। एवञ्च आकांक्षादीनि शब्दबोधसहकारि कारणानि इति सिद्धान्तः। न्यायवार्तिक तात्पर्यटीकायाम् उक्तं वर्तते: तस्मात् पदानि कृतसंकेतानि स्वार्थान् स्मारयन्ति। आकांक्षा योग्यता सत्ति सद्रीचीनानि अदृष्टपूर्वं वाक्यार्थं बोधयन्ति इति तात्पर्यटीकाकारे उक्तम्। एवम् अन्यत्रापि शब्दबोध साकारिकारणेषु आकांक्षायाः स्वरूपं पूर्वं पाठितम्। एवं योग्यता नाम कीदृशी अयमंशः अपि पूर्वं पाठितः। इदानीम् आसक्तेः स्वरूपं निरूप्यते। आसक्तिः न सर्वबोधे कारणम्। अयं नागेशस्य अभिप्रायः। किन्तु मन्दस्य अविलम्बेन शब्दबोधे आसक्तेः कारणत्वम्। अमन्दस्य तु आसक्त्यभावेपि बोधः भवति। अतः सर्वत्र आसक्तेः कारणत्वं न स्वीक्रियते। का नाम आसक्तिः? अन्वयपदार्थानां
तद्बोधक पदानां च प्राथमिकोपस्थिति आसक्ति। यदि अन्वय पदार्थानां तद्बोधक पदानां च अव्यवधानेन आसक्ति इच्युच्यते तरी पूर्व किमुक्तं अन्वय पदार्थानां तद्बोधक पदानां च प्राथमिकोपस्थिति आसक्ति इच्युक्तं। यदि तदा उच्यते अर्थात् अन्वय पदार्थानां तद्बोधक पदानां च अव्यवधानेन उपस्थितिः पूर्वं प्राथमिकोपस्थितिः इच्युक्तं अव्यवधानेन उपस्थितिः आसक्तिः इच्युच्यते तर्हि गिरिर्भुक्तं अग्निमान् देवदत्तेन गिरिर्भुक्तं अग्निमान् देवदत्तेन अत्र आसक्तिभ्रमात् शब्दबोधः इति प्रवादः कथं संगच्छते इति प्रश्नः। अन्वयपदार्थानां एवं तद्बोधकानां च अव्यवधानेन आसक्तिः अव्यवधानेन उपस्थितिः आसक्तिः इति चेत् अत्र अव्यवधानेन उपस्थितिः नास्ति, गिरिः अग्निमान् भुक्तं देवदत्तेन इति वक्तव्यम्। परन्तु कथं वाक्यं वर्तते गिरिर्भुक्तम् अग्निमान् देवदत्तेन, परन्तु अत्र आसक्तिभ्रमात् शब्दबोधः इति प्रवादः कथं सङ्गच्छते इति प्रश्नः। गिरि अग्निमत्पदयोः अव्यवधानदशायां तस्यैव आसक्तित्वम्, अतः किमुक्तं प्राथमिकोपस्थितिः इत्युक्तम्। एतादृश दोषवारणाय प्राथमिकोपस्थितिः आसक्तिः इति प्राथमिकत्वं प्राथमिकेति विशेषणं गृहीतम्। एवञ्च प्राथमिकबोधाभावेनैव अनासन्नत्वप्रवादः, आसक्तिः नास्ति इति प्रवादः व्यवहारः कुतः प्राथमिकबोधः नास्ति इति। काव्ये एवम् अन्यत्र तत्र आसक्तिः सामान्यतः न वर्तते, दूरान्वयः वर्तते। प्राथमिक सर्वान् प्रति प्रायेण प्राथमिकबुद्धेरेव वक्तुः उद्देश्यत्वम्, प्राथमिक उपस्थितिः। कुतः इत्युक्तौ काव्यनाटकादौ तत्र अव्यवधानेन अर्थात् एतत्पदोत्तरम् एतत्पदम् यथा चैत्रः तण्डुलं भजति इति अव्यवधानेन पदानाम् उच्चारणं तथा काव्यनाटकादौ न दृश्यते। तत्र दूरान्वयः, तत्र एकत्र क्रियापदं वर्तते अन्यत्र कारकं वर्तते, तदन्वये अन्यत् कारकम् अन्यत्र वर्तते, विशेषणानाम् एवं विक्षेपः दृश्यते, एवं दूरान्वयः वर्तते। एकम् उदाहरणमुच्यते, अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः कुमारसम्भवे। तत्र अस्त्युत्तरस्याम् अस्ति क्रियापदम् आदौ अस्ति, हिमालयः द्वितीयपादे वर्तते, देवतात्मा हिमालयो नाम नगाधिराजः उत्तरस्यां दिशि अस्ति इति क्रमान्वयबुद्धिः प्रथमतः जायते। सा च प्राथमिकोपस्थितिः शब्दबोधं प्रति कारणम्। मन्दबुद्धीनाम् इयं प्राथमिकोपस्थितिः अविलम्बानां शब्दबोधजनने हेतुः भवति। ये अमन्दबुद्धयः वर्तन्ते तेषां प्राथमिकोपस्थितिरूप आसत्यभावेऽपि, आसक्तिः नाम प्राथमिकोपस्थितिः तदेव तत्स्वरूपम्, तदभावेऽपि अमन्दबुद्धीनां बोधः भवति।
एवञ्च अनासन्न स्थले योजनावाक्यात् विलम्बेन बोधः इत्येतावतैव अनासन्नत्वव्यवहारः। यदि देवदात्मा हिमालयो नाम नगाधिराजः उत्तरस्यां दिशि वर्तते इत्युक्तौ आसक्तिः नाम अव्यवधानेन उच्चारणम्, परन्तु अनासक्तिः इत्युच्यते। अनासक्तिः इत्युक्तौ अस्त्युत्तरस्याम् इत्युक्तौ प्राथमिकोपस्थितिः तत्र अपेक्षते, योजनावाक्यात् विलम्बेन बोधः जायते इति तावन्मात्रम् तावन्मात्रेण अनासन्नत्वव्यवहारः। एवञ्च अनासन्नस्थले योजनावाक्यात् विलम्बेन बोधः। गिरिर्भुक्तमग्निमान् देवदत्तेन, गिरिरग्निमान् भुक्तं देवदत्तेन, अयं क्रमिकान्वयः योजनावाक्यम्। मन्दस्य बोधेऽपि विलम्बः अस्त्येवेति अनासन्नस्थले योजनावाक्यात् अर्थात् प्राथमिकोपस्थित्या शब्दबोधः जायते। अत्र आक्षेपः क्रियते, भवता किमुक्तं योजनावाक्यात् बोधः इत्युक्तम्। यदि योजनावाक्यात् बोधः इत्युच्यते तर्हि अस्मात् पदात् अयमर्थः बुद्धः। तत्र किमुक्तम्? अस्मात् पदात् अयमर्थः बुद्धः। भवता किमुक्तम्? योजनावाक्यात् इत्युक्तम्, परन्तु अत्र पदात् इति अस्ति, अनुभवविरोधः किल? इत्युक्तौ अत्र यतः पदानां योजनस्य वाक्यरूपत्वात् पदसमुदायरूपत्वेन पदत्वाभावात् पदजन्यत्वं बोधे विरुद्धं किल इति शङ्का। तस्य समाधानमुच्यते, सत्यं कथं पदात् अयमर्थः बुद्धः इति व्यवहारः? इत्युक्तौ पदानामपि बोधे उपयोगः कथं वर्तते? इत्युक्तौ योजनावाक्यसम्पादनद्वारा पदानामपि बोधं प्रति उपयोगः वर्तते। एवञ्च पदात् अयमर्थः बुद्धः योजनावाक्यसम्पादनद्वारा इति वक्तव्यम्। एवञ्च अनुभवविरोधः नास्ति। मन्दस्य अविलम्बेन शब्दबोधे आसक्तेः कारणत्वम् अङ्गीकृतम्, अमन्दस्य मास्तु आसक्तिः। आसक्त्यभावेऽपि पदार्थोपस्थितौ आकाङ्क्षाज्ञानवतः बोधः अविलम्बेन भवति। अतः अमन्दानां बोधे आसक्तेः कारणत्वं नास्ति, नाम अमन्दस्य आकाङ्क्षाज्ञानं वर्तते। कस्यां दिशि? उत्तरस्यां। कः वर्तते? हिमालयः। सः कीदृशः? एवं तत्र आकाङ्क्षाज्ञानं वर्तते। एवञ्च स्वतः तस्य अविलम्बेन भवतीति योजनावाक्य अपेक्षां विना शब्दबोधः भवतीति अमन्दानां बोधे आसक्तेः कारणत्वं नास्ति। अयं विषयः नवदां दद्गर्वजनवरे इति सूत्रे भाष्ये ध्वनितः। तत्र सूत्रे भाष्ये स्वरदीर्घयलोपेषु लोपाजादेशो न स्थानिवत् इति वक्तव्यम् इत्युक्त्वा तस्य उदाहरणानि प्रदर्शितानि। तदुत्तरं तर्हि वक्तव्यम्, अर्थात् स्वरदीर्घयलोपेषु लोपाजादेशो न स्थानिवत् इति वक्तव्यं किल इति प्रश्ने न वक्तव्यम्। अयमर्थः तर्हि कथं
कथम सिद्ध्यति कः अर्थः लोपरूप अजादेशः कथम सिद्ध्यति इत्युक्तो तस्य समाधानम् उच्यते लोपोपि प्रकृतः आदेशोपि एवं रीत्या तत्र समाधानम् उक्तम् ततः आक्षेपः कृतः आनुपूर्वेण लोपः यत्र अन्यत्र कुत्रापि वर्तते एवं अच् अन्यत्र कुत्रापि वर्तते आदेशः एवं वाक्ये एकत्र एकं पदम् अन्यत्र अन्यम् अन्यत् पदं वर्तते आनुपूर्व्या तेषां सन्निवेशः नास्ति आनुपूर्व्येन सन्निविष्टानामेव यथेष्टं सम्बन्धः दृश्यते एतानि लोप अजादेशः इति लोपः अच् आदेशः न स्थानिवत् एतेषाम् आनुपूर्व्या एकत्र सन्निवेशः नास्ति किल इति प्रश्नः कृतः तदुत्तरं तस्य समाधानमुक्तम् अनानुपूर्व्येणापि सन्निविष्टानां यथेष्टमभिसम्बन्धो भवति अनानुपूर्व्येणापि अनुपूर्वी मास्तु नाम तथापि अनानुपूर्व्येण सन्निविष्टानां यथेष्टमभिसम्बन्धः भवति तस्य एकम् उदाहरणं प्रदर्शितं भाष्ये अनद्वाहम् उदहारि या त्वं हरसि शिरसा कुम्भं भगिनी साचीनम् अभिद्रा साचीनम् अभिधावन्तम् अद्राक्षीः अत्र अनुपूर्वी नास्ति तथापि यथेष्टम् अभिसम्बन्धः भवति कथम् अत्र सम्बन्धः एकवारं पश्यामः कथमस्ति अनद्वाहम् उदहारि भगिनी भगिनी अन्यत्र कुत्रापि अस्ति दूरे वर्तते अत्र समन्वयः अन्वयः कथम् उदहारि हे भगिनी या त्वं कुम्भं हरसि शिरसा अनद्वाहं साचीनम् अभिधावन्तम् अद्राक्षीः अयम् अन्वयः साचीनं नाम तिर्यग्गच्छन्तम् अत्र अनानुपूर्व्येन सन्निविष्टानामपि सम्बन्धः एवञ्च आसत्यभावेऽपि पदार्थोपस्थितौ आकाङ्क्षावशात् बुद्ध्युत्पत्त्यनुसारेण अर्थात् यथा तत्र आकाङ्क्षादिवशात् अन्वयः तदनुसारेण तत्र बोधः जायते केषाम् अमन्दानाम् अतः तत्र आसक्तेः अपेक्षा नास्ति एतावत्पर्यन्तम् किमुक्तम् आसक्त्यभावस्थले मन्दस्य योजनावाक्यात् बोधः भवति इत्युक्तम् इदानीम् अस्मात् पदात् अयमर्थः बुद्धः इति अनुभवः वर्तते इत्यनुभवात् श्रूयमानवाक्यादेव बोधः न तु योजनावाक्यकल्पनया श्रूयमानवाक्यादेव बोधः वाक्यकल्पनायाः आवश्यकता नास्ति इति स्पष्टयति ग्रन्थकारः कथम् इत्युक्तौ तदेव निरूप्यते वस्तुतः योजनावाक्यकल्पना मास्तु योजनाकल्पक आकाङ्क्षादिना तत्र योजना अपेक्ष्यते तत्र आकाङ्क्षादिसहकारेणैव आकाङ्क्षादिनैव अर्धयोजनाकल्पनमेव उचितम् मध्ये पुनः आसक्तेः कारणत्व आवश्यकता कुतः स्वीक्रियते अतः मन्दस्य सा अर्थयोजना विलम्बेन भवति अमन्दस्य तु शीघ्रमेव
एवमेव कथनम् उचितम्। आसक्तिर्नाम अत्र मणिकाराणाम् अभिप्रायः कः आसक्ति विषये एकवारं परिशीलयामः। चिन्तामणिकाराणाम् आसक्तिर्नाम अव्यवधानेन अन्वयप्रतियोग्युपस्थितिः। अन्वयप्रतियोगिनोः पदार्थयोः अव्यवधानेन उपस्थितिः आसक्तिः इति मणिकारे उक्तम्। अव्यवधानेन उपस्थितिः पदतदर्थयोः इति स्वाव्यवहितत्वसम्बन्धेन तत्पदार्थोपस्थितिविशिष्टा तत्पदार्थोपस्थितिः तत्पदार्थे तत्पदार्थस्य आसक्तिः इति फलितार्थः इति कैश्चित् मणिग्रन्थः व्याख्यातः। तच्छब्दघटिततया एवं मणिग्रन्थः व्याख्यातः। अन्ये अन्वयप्रतियोगिपदम् अन्वयप्रतियोग्युपस्थापकपदपरम्। अन्वयप्रतियोग्युपस्थितिः इत्युक्तं मणिग्रन्थे। तत्र अन्वयप्रतियोगिपदम् अन्वयप्रतियोग्युपस्थापकपदपरम् तथा च तदुपस्थापकपदोपस्थित्यव्यवधानेन तदुपस्थापकपदोपस्थितिः तयोः आसक्तिः। नाम पदार्थपर्यन्तं नैव गतम्। अर्थात् पूर्वं किमुक्तम्? पदार्थोपस्थितीनां पदार्थ उपस्थितीनां अव्यवधानेन इति पूर्वमुक्तं पदार्थ तदुपस्थिति। अर्थात् पदार्थोपस्थितीनां अव्यवधानेन न तु पदार्थोपस्थितीनां अव्यवधानेन अपेक्षितम् इति अन्येषां व्याख्यानम्। अर्थात् अत्र मतद्वयमस्ति। किमुक्तम्? स्वाव्यवहितत्वसम्बन्धेन तत्पदार्थोपस्थितिविशिष्टा तत्पदार्थोपस्थितिः तत्पदार्थे तत्पदार्थस्य आसक्तिः। तत्पदार्थे तत्पदार्थस्य आसक्तिः इति अर्थपरतया व्याख्यातः मणिग्रन्थः कैश्चित् इति एकं मतम्। अन्येषां मतं कथं वर्तते? अन्वयप्रतियोगिपदम् अन्वयप्रतियोग्युपस्थापकपदपरम्। अव्यवधानेन अन्वयप्रतियोग्युपस्थितिः आसक्तिः इत्युक्तं किल। एवञ्च अन्वयप्रतियोग्युपस्थापकपदपरम् अन्वयप्रतियोगिपदम् तथा च तदुपस्थापक पदोपस्थित्यव्यवधानेन तदुपस्थापक पदोपस्थितिः तयोः आसक्तिः इति न तु पदार्थोपस्थितीनाम् अव्यवधानेन इति एतस्य अपेक्षा नास्ति इति अंशद्वयमागतम्। आसक्तियोग्यताकाङ्क्षा तात्पर्यज्ञानमिष्यते कारणम् सन्निधानं तु पदस्य आसक्तिरुच्यते कारिकावलिः। यत्पदार्थेन यत्पदार्थस्य अन्वयः अपेक्षितः तयोः अव्यवधानेन उपस्थितिः शब्दबोधे कारणम् इति मुक्तावल्याम् अन्वयप्रतियोग्युपस्थापकपदयोः अव्यवधानेन ज्ञानम् आसक्तिरित्याहुः विश्वनाथपञ्चाननाः। किमुक्तम्? तैः अन्वयप्रतियोग्युपस्थापकपदयोः अव्यवधानेन ज्ञानम् आसक्तिः इति। नव्यास्तु उक्त आसक्तिः
मौन श्लोके न संभवति तत्र पदाभावेन पद अव्यवधान असंभवात् अतः अव्यवधानेन वृत्त्या पदजन्य पदार्थोपस्थितिः आसक्तिरिति एवं आहुः इदं नव्यमतम् रामरुद्रीकारैः मुक्तावलीकारमतं समर्थितम् पदानां अविलम्बेन उच्चारणं सन्निधिः इति तर्कसंग्रहे उक्तम् अविलम्बेन पदार्थोपस्थितिः सन्निधिः इति दीपिकाकारैः उक्तम् न्यायकौस्तुभे पदवृत्तिज्ञानजन्य पदार्थोपस्थितिरेव आसक्तिः न तु अव्यवधानेन पदार्थोपस्थिति न तु अव्यवधानेन पदार्थोपस्थितिः पदयोः अव्यवधानं वा अन्वयिनां पदार्थानां तद्बोधकपदानां च अव्यवधानेन प्राथमिकी उपस्थितिः आसक्तिः मन्दस्य अविलम्बेन शब्दबोधे आसक्तिरपि कारणम् इति नागेशेन प्रतिपादितं वर्तते आकांक्षादिवत् तात्पर्यज्ञानस्यापि शब्दबोधहेतुत्वम् अङ्गीकुर्वन्ति दार्शनिकाः तत्र नैयायिकरीत्या आसक्तिस्वरूपं प्रदर्शितं वर्तते तत्र आकांक्षा योग्यता आसक्तिः एते अंशाः एतावत्पर्यन्तम् एवं निरूपिताः नाम नैयायिकोक्तरीत्या आसक्तेः स्वरूपं प्रदर्शितं वर्तते मञ्जूषाकारस्य अभिप्रायः आशयः प्रदर्शितः आसक्तेः सर्वत्र कारणत्वमुक्तम् नैयायिकादिभिः मन्दस्य शब्दबोधं प्रति हेतुत्वमुक्तम् मञ्जूषा कृता इदानीम् आकांक्षा योग्यता आसक्तिः त्रयम् निरूपितं वर्तते तात्पर्यज्ञानं निरूप्यते तात्पर्यज्ञानस्यापि शब्दबोधहेतुत्वम् अङ्गीकुर्वन्ति अन्ये नाम नागेशात् भिन्नाः अन्ये दार्शनिकाः नैयायिकादयः तदेव विव्रियते घटमानया इति वाक्यम् घटकर्मक आनयन बोधेच्छया नोच्चारितम् इति घटकर्मक आनयन बोधेच्छया उच्चरितत्वाभावज्ञानम् एवम् घटमानय इति वाक्यम् पटकर्मक आनयन बोधेच्छया उच्चरितम् इत्येवम् अन्वयबोधेच्छया उच्चरितत्वप्रकारकम् ज्ञानम् वा यदि वर्तते तदानीम् घटकर्मक आनयन बोधः न भवति घटमानया इति वर्तते परन्तु घटकर्मक आनयन बोधेच्छया नोच्चारितम् इति तादृशं ज्ञानं वर्तते अथवा पटकर्मक आनयन बोधेच्छया इदं वाक्यमुच्चरितम् इति ज्ञानं वर्तते तदानीं घटकर्मकमानयनम् इति बोधः न भवति अनयोः ज्ञानयोः घटमानय इति वाक्यजन्य घटकर्मक आनयन बोधं प्रति प्रतिबन्धकत्वं कल्पनीयम् तथा सति गौरवं वर्तते अतः लाघवात् घटकर्मक आनयन बोधं प्रति घटमानय इति वाक्यम् घटकर्मक आनयन बोधेच्छया उच्चरितम् इत्येवं तात्पर्यज्ञानं कारणमिति वक्तव्यं लाघवात् एवञ्च शब्दबोधं प्रति इदं वाक्यम् एतदर्थप्रतीतीच्छया वक्त्रा उच्चारितम् इत्याकारकतात्पर्यग्रहः हेतुः इति न
वैयायिकादयः तात्पर्यज्ञानस्य शब्दबोधकारणत्वम् अङ्गीकुर्वन्ति. उक्तरीत्या तात्पर्यज्ञानम् शब्दबोधम् प्रति कारणम्. नानार्थकस्थलम् वर्तते सैन्धवमानय. तत्र सैन्धवपदम् लवणबोधेच्छया उच्चरितम् इत्येवम् पदविषयकः तात्पर्यग्रहः शब्दबोध हेतुः. तात्पर्यग्राहकम् च प्रकरणादिकम् वर्तते. कुतः सैन्धवमानय सैन्धवपदम् नानार्थेषु शक्तम् वर्तते. तत्र सैन्धवपदम् नानार्थेषु नाम तत्र सैन्धवपदम् अर्थद्वये शक्तम्, लवणे एवम् अश्वे च शक्तम्. प्रकृते सैन्धवमानय इत्यत्र सैन्धवपदम् लवणरूपार्थबोधेच्छया प्रयुक्तम् वा अश्वरूपार्थबोधेच्छया प्रयुक्तम् वा इति सन्देहः जायते. तात्पर्यसन्देहः. तात्पर्यग्राहकाः तन्निश्चायकाः संयोगादयः वर्तन्ते. तात्पर्यसन्देहे सति संयोगो विप्रयोगश्च शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः इति संयोगादयः कतिचन मुक्ताः. शब्दार्थस्य अनवच्छेदे तात्पर्यसन्देहे सति तदपाकरणद्वारा विशेषस्मृतिहेतवः अर्थात् अर्थविशेषनिर्णायकाः संयोगादयः. उपस्थितानां बहूनां मध्ये एकतरमात्रार्थतात्पर्यनिर्णयद्वारा तन्मात्रार्थविषयक अन्वयबोधजनकाः संयोगादयः. अत्र सामर्थ्यमेव एकं मुख्यं निर्णायकम्. तन्निर्णायकाः संयोगादयः तद्व्यञ्जकप्रपञ्चः. तैः सामर्थ्यमेव अभिव्यज्यते इति मञ्जूषाकृत स्पष्टीकृतम्. सशङ्खचक्रो हरिः संयोगस्य उदाहरणम्. हरिः अयम् नानार्थकः. अत्र शङ्खचक्रसंयोगः. अशङ्खचक्रो हरिः शङ्खचक्रवियोगः. एवञ्च हरिशब्दः यद्यपि नानार्थकः तथापि आद्ये संयोगेन द्वितीयवाक्ये विप्रयोगेन प्रकृते हरिशब्दस्य विष्णुरूपार्थः इति निर्णयः जायते. एवं रामलक्ष्मणौ साहचर्येण उभयोः युगपदेव नियमनम्. अतः अन्योन्याश्रयदोषः नास्ति. अन्यथा रामसाहचर्यात् लक्ष्मणः दाशरथिः, लक्ष्मणसाहचर्यात् रामः दाशरथिः इति अन्योन्याश्रयः स्यात्. साहचर्यं नाम सादृश्यम्. एवम् अन्यत्रापि एवं रीत्या संयोगादयः तत्र तात्पर्यसन्देहे सति तन्निश्चायकाः भवन्ति. अत्र शङ्का जायते मौनिपुरुषेण लिखितात् वाक्यात् बोधः भवति. तत्र इदं वाक्यम् एतदर्थतात्पर्येण उच्चरितम् इत्येवं रूपं तात्पर्यं तत्र न गृहीतमिति कथं तत्र बोधः जायते इति चेत् तत्रापि मौनिलिखितवाक्यस्थलेऽपि मौनिनः सूक्ष्मोच्चारणम् वर्तते. अतः तत्रापि उच्चरितत्वप्रकारकतात्पर्यग्रहः तत्र भवत्येव इति समाहितम् वर्तते. आकाङ्क्षादिज्ञानवत् तात्पर्यज्ञानमपि शाब्दबोधकारणम् इति दर्शनान्तरीयमतम् अनूदितम् वर्तते नागेशेन मञ्जूषायाम्. अत्र तात्पर्यस्य स्वरूपम् किम् इति प्रथमतः ज्ञातव्यम्. किं तत् तात्पर्यम्? तदेव परम् यस्य तत्
तत्परम तस्य भावः तात्पर्यम् परशब्दस्य साध्यम् प्रतिपाद्यम् प्रयोज्यम् उद्देश्यम् एवं रीत्या चत्वारः अर्थाः वर्तन्ते। तत्परत्वेन कथ्यमानं पदं वाक्यं वा उक्तेषु चतुर्षु यद्विषयकं भवति सः तात्पर्यार्थः। आद्याः त्रयः पक्षाः नाम साध्यं प्रतिपाद्यं अनन्तरं प्रयोजनं ते निरस्ताः एवञ्च तदुद्देश्यकत्वं तात्पर्यम् इति कुसुमाञ्जलौ सिद्धान्तितं वर्तते। उद्देशः इच्छा अर्थात् यदुद्देशेन शब्दः प्रवृत्तः सः तत्परः नाम तद्विषयक इच्छाधीनत्वं तत्परत्वं। यद्विषयक ज्ञानेच्छया यः शब्दः प्रयुक्तः सः तत्तदर्थः इति कुसुमाञ्जलीकाराणाम् अभिप्रायः। न्यायकौस्तुभमाश्रित्य तात्पर्यनिरूपणे कश्चन विशेषः। नानार्थकस्थले तात्पर्यनिर्णयस्य हेतुत्वेऽपि शब्दसामान्ये तस्य हेतुत्वे प्रमाणं नास्ति इति शंका आगता। सा शंका एवं समाहिता लवणादिशक्त नानार्थक सैन्धवादि पदस्थले लवणादि तात्पर्यज्ञानस्य हेतुत्वे कल्पनीये नानार्थशक्त सैन्धवादि पदजन्य लवणादि शब्दत्वस्य कार्यतावच्छेदकत्वे गौरवेण सैन्धवादि पदजन्य लवणादि शब्दत्वमेव कार्यतावच्छेदकम् लाघवात् इत्यादि ग्रंथ संदर्भेण तत्र विचारः कृतः। घटमानया तत्र कर्मत्व विशेष्यक आधेयता संसर्गक घट प्रकारक प्रतीतीच्छा वक्तुः तात्पर्यम्। घटकर्मकम् तादृशेच्छया उच्चरितम् इदं वाक्यम् इत्याकारकं श्रोतुः तात्पर्यज्ञानं शब्दबोधे कारणम् इति न्यायग्रन्थेषु स्पष्टं वर्तते। तत्प्रतीतीच्छया उच्चरितत्वं तात्पर्यम् तात्पर्यज्ञानञ्च वाक्यार्थज्ञाने कारणम् नानार्थानुरोधात् इति तर्कसंग्रह दीपिकायां स्पष्टम्। एवञ्च तात्पर्यज्ञानस्य सामान्यतः शब्दबोधकारणत्वं कैश्चिदुक्तम्। कैश्चित् नानार्थकस्थले अर्थनिश्चयाय तात्पर्यज्ञानस्य कारणत्वमुक्तम्। अर्थात् यथा कथञ्चित् तात्पर्यज्ञानस्य कारणत्वम् अङ्गीकृतम्। परन्तु मञ्जूषा कृता मञ्जूषायां तात्पर्यज्ञानस्य शब्दबोधहेतुत्वम् इति मतं प्रथमतः अनूदितम्। तन्मतमनूद्य तदनन्तरं तन्मतं निरस्तम्।